अथ कठोपनिषत् अथ पंचमी वल्ली। पुरमेकादशद्वारमजस्या वक्रचेतसः अनुष्ठाय न शोचति विमुक्तश्च विमुच्यते। एतद्वै तत् हंसशुचिशब्दसुरान्तरिक्षसद्दोत वेदिशदतिर्दुरो न सत् ऋषध्वरसधृतशब्दयोमसध्वजा ऋतजा अदृजा ऋतं बृहत् ऊर्ध्वं प्राणमुन्नयत्यपानं प्रत्यगस्यति मध्ये वामनमासीनं विश्वे देवा उपासते। अस्य विस्रसमानस्य शरीरस्तस्य देहिनः देहाद्विमुच्यमानस्य किमत्र परिशिष्यते। एतद्वै तत् न प्राणी न नापानी न मर्त्यो जीवति कश्चन इतरेण तु जीवन्ति यस्मिन्नेतावुपाश्रितौ। इंतत इदं प्रवक्ष्यामि गुह्यं ब्रह्म सनातनं यथा च मरणं प्राप्य आत्मा भवति गौतम। योनिमन्ये प्रपद्यन्ते शरीरस्त्वाय देहिनः स्थापुमन्येऽनुसयन्ति यथा कर्म यथा श्रुतम्। य एष सप्तेषु जागर्ति कामं कामं पुरुषो निर्मिमानः तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते। तस्मिल्लोकाश्रिता सर्वे तदुनात्येति कश्चन। एतद्वै तत् अग्निर्यथौको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च। सूर्यो यथा सर्वलोकस्य चक्षुः न लिप्यते चाक्षुषोर्बाह्यदोषैः एकस्तथा सर्वभूतान्तरात्मानं लिप्यते लोकदुःखेन बाह्यः। एको वशी सर्वभूतान्तरात्मा एकं बीजं बहुधा यः करोति तमान्तस्तं योऽनुपश्यन्ति धीराः तेषां सुखं शाश्वतं नेतरेषाम्। नित्यो नित्यानां चेतनश्चेतनानां एको बहूनां यो विदधन्ति कामान् तस्मात्मस्तं योऽनुपश्यन्ति धीराः तेषां शान्तिः शाश्वती नेतरेषाम्। तदेतदिति मन्यते निर्देशं परमं सुखं कथं नु तद्विजानीयां किमु भाति विभाति वा। न तत्र सूर्यो भान्ति न चन्द्रतारकं नीमादिद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति। इति पंचमी वल्ली।